अथ गरुडकवचम्। हरि ओम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप्-छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटे विनीतासुतः, नेत्रे तु सर्पः पातु कर्णो पातु शूराहतः, नासिकां पातु सर्पारिः वदनं विष्णुवाहनः, सूर्यताडु च कण्ठे च भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः, स्तनौ मे विहगः पातु हृदयं पातु सर्पः, नाभिं पातु महातेजः कटिं मे पातु वायुनः, उरु मे पातुरगिरिः गुल्फो विष्णुरथः सदा, पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिंस्तथा, रोमकूपानि मे वीरो त्वचं पातु भयापः, इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं, यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति, त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः, द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे श्रीगरुडकवचं सम्पूर्णम्। ॐ सुपर्णं वैनतेयं च नागारिं नागभीषणं, जितान्तकं विसारिं च अजितं विश्वरूपिणं, गरुत्मन्तं खगश्रेष्ठं तार्क्ष्यं कश्यपनन्दनं, द्वादशैतानि नामानि गरुडस्य महात्मनः, यः पठेत् प्रातरुत्थाय स्नाने वा शयनेऽपि वा, विषं न क्रामते तस्य न च हिंसन्ति हिंसकाः, संग्रामे व्यवहारे च विजयस्तस्य जायते, बन्धनान् मुक्तिमाप्नोति यात्रायां सिद्धिरेव च। इति श्री बृहत्तन्त्रसारे श्रीगरुडस्य 12 नामस्तोत्रं सम्पूर्णम्।